पूर्वं वरेण्यं वदतं सरेतं श्रीमानरेशं गुरुवै परेशं गुरुर्वै प्रणम्यं सदैवं प्रणम्यं गुरुर्वै नमामि। अचिन्त्यरूपं भवमेकरूपं प्राणोच्छ्वासं प्रहितं सदैव आत्मा स्वरूपं अपरेयजेयं गुरुर्वं नमामि। न जानामि पूर्वं न मंत्रं न तंत्रं न योगं न क्षेमं पुरुषं वदेम्यं न जानामि वित्तं प्रहितं प्रदेयं गुरुर्वै नमामि। सुनाथो न चिन्त्यं द ब्रह्मं स्वरूपं विष्णुश्च रुद्रं सहितं सदैव ज्ञानेव मूर्तवदतं भवनित्यरूपं गुरुर्वं नमामि। अहो भावरूपं महिशान्तरूपं शान्तस्वरूपं विष्णुस्वरूपं चैतन्यरूपं परं मदेवं गुरुर्वै नमामि। आहारूपनित्यं भवोत्थावनित्यं सहेत्थावनित्यं भवतं सदेय अपारो परे पूर्वमदैव नित्यं गुरुर्वै नमामि।